यस्तु एवं विधान वादान् यथाश्रुतार्थान् गृह्णाति सः पश्वन्तरेषु अपशुत्ववादम् आदित्यो यूपः इत्यादि च यथाश्रुतं गृह्णीयात्। इंद्रो मायाभिः पुरुरूपयीयते इति अस्ति। इंद्रो मायाभिः पुरुरूपयीयते इति शास्त्रं वर्तते, श्रुतिः वर्तते। अनया श्रुत्या मायामयत्वं नाम भ्रान्तिसिद्धत्वं जगतो ज्ञायते इति पूर्वपक्षः। तत्र वदति एते वादाः नेह नानास्ति किंचन इंद्रो मायाभिः पुरुरूपयीयते इत्याद्याः श्रुतयः यथाश्रुतार्थकाः न भवन्ति। यदि यः कश्चन यथाश्रुतार्थं गृह्णीयात् सः अपशवो वा अन्येगो अश्वेभ्यः इति वाक्यस्यापि यथाश्रुतार्थं स्वीकुर्यात्। गवाश्वभिन्नाः पशवः एव न भवन्ति इति तत्श्रुत्यर्थः। सः अर्थः स्वीकर्तव्यः स्यात्। अयम् एकः विषयः। द्वितीयः विषयः आदित्यो यूपः इति अर्थवादः वर्तते। आदित्यस्य यूपत्वं वा यूपस्य आदित्यत्वं वा न संभवति। अतः सारूप्येण तत्र प्रशंसा स्वीक्रियते। तत्रापि यथाश्रुतार्थः स्वीक्रियताम् आदित्यस्य यूपत्वम् इति। तत्र प्रमाणान्तर विरोधः अस्ति। अतः आदित्यो यूपः अपशवो वा अन्येगो अश्वेभ्यः इत्यादौ यथाश्रुतार्थः न स्वीक्रियते इति चेत् अत्रापि यथाश्रुतार्थः न स्वीक्रियताम्। प्रमाणान्तर विरोधस्य सत्त्वादेव प्रपञ्चस्यापि असत्यत्वं वैराग्यजननार्थम् आत्मनश्च परमार्थत्वं मुमुक्षूणाम् उत्साहजननार्थम्। प्रपंचस्य असत्यत्वम् उच्यते किल कुत्रचित्। तत् किमर्थम् उच्यते? वैराग्यजननार्थम् उच्यते। आत्मनः परमार्थत्वं किमर्थम् उच्यते? मुमुक्षूणां तत्र उत्साहजननार्थं। ये मुमुक्षवः तेषाम् आत्मनि उत्साहः अपेक्षितः। तदर्थम् आत्मा सत्यः, प्रपञ्चः असत्यः इति उच्यते। विस्पष्टञ्च एतत् मृत्पिण्ड विकार दृष्टान्त दर्शनात्। मृत्पिण्ड विकार दर्शनेन इदं विस्पष्टं भवति। किं विस्पष्टं भवति इति स एव लिखति। ततश्च यथा कारणभूत मृत्पिण्ड विज्ञानेन मृन्मयः विकारः सर्वः विज्ञातो भवति। शरावादि विकारो हि कारणभूत मृत्पिण्ड ज्ञानेन ज्ञातो भवति इति उक्त्वा श्रुतिः वदति वाचारम्भणं नाम वागालम्बनम् इत्यर्थः। नामधेय मात्रं मृत्तिकेत्येव सत्यं, मृत्तिका इत्येव सत्यम्। एवं प्रपञ्चोऽपि सद्विज्ञानेन विज्ञातो भवति। विकारो हि वाचारम्भणं नामधेय मात्रं सत् इत्येव सत्यं। सत् सच्छब्दवाच्यं ब्रह्म इत्येव सत्यम् इति युक्ते किं ज्ञायते? जगत् असत्यमिति न ज्ञायते। एतत् ज्ञायते यथा आविर्भाव तिरोभाव धर्म नानाविधः विकारः शरावादि प्रपञ्चः मृत्तिका च सर्वत्र अनपायिनी तेषां कारणम्। आविर्भाव तिरोभाव धर्म शरावादिः भवति। मृत्तिका तु सर्वत्र अनपायिनी, सर्वत्र अनुवर्तते, सर्वत्र अनपायिनी मृत्तिका। अतः कार्यकारणयोः अवस्था मात्र भेदः स्वीक्रियते। पिण्डत्वावस्था कारणे स्वीक्रियते, घटत्वावस्था कार्ये स्वीक्रियते। स्वरूपतः भेदः नास्ति। एवञ्च कारणज्ञानेन तत्सर्वं कार्यम् अवस्थाभेदेन अज्ञातमपि स्वरूपेण ज्ञातं भवति। मृत्पिण्डज्ञानेन घटः शरावः इत्यादीनि कार्याणि तत्तद् अवस्थाविशेषविशिष्टतया अज्ञातानि भवन्ति चेदपि तत्तद् अवस्थाविशेषविशिष्टतया अज्ञातानि भवन्ति चेदपि
पिण्ड मृत्ववेषेण पिण्डत्ववेषेण ज्ञातान्येव भवन्ति। एकविज्ञानेन सर्वविज्ञानम् इत्यस्य अयमेव अर्थः। इदं वाक्यं तु मनसि धर्तव्यम्। एवं व्याख्यानं तत्र वेदान्तग्रन्थेषु स्पष्टतया नास्ति। अस्माकं भाष्यकारस्य अभिप्रायः अयमेव, परन्तु तत्रापि एतादृशवाक्यं मया न दृष्टं। कारणज्ञानेन सर्वं कार्यम् अवस्थाभेदेन अज्ञातमपि स्वरूपेण ज्ञातं भवति। अयं सिद्धान्तः पार्थसारथिमिश्राणां। तत्र किं भवति, ज्ञानद्वयं नास्ति। एकविज्ञानेन सर्वविज्ञानम् इति तु नास्ति। एकविज्ञानमेव सर्वविज्ञानम्। इदम् एकविज्ञानं सर्वविषयकविज्ञानं भवति। सर्वविषयकविज्ञानं भवति। कारणविज्ञानं कार्यकारणयोः अभेदात् केनचित् एकेन आकारेण सर्वकार्यविषयकम् इदं ज्ञानं भवति इत्यर्थः। तदेव अत्र लिखति अग्रे, तथा प्रपञ्चोऽपि आविर्भाव तिरोभाव धर्मा अनवस्थायी तत्कारणञ्च आत्मा सद्रूपः सर्वानुयायी न अपाय धर्म आत्मनो नाशः नास्ति। तस्मिन् विज्ञाते सर्वं तदात्मकम् अविज्ञातमपि तदात्मकम् अविज्ञातमपि व्यासरूपेण एवं अन्वयः। अविज्ञातमपि व्यासरूपेण समासेन ज्ञातं भवति इति एतदत्र विवक्षितम् इति। तस्माद् एकस्यैव आत्मनः परिणामः अयं भेदप्रपञ्चः न तु असन्नेव। भेदप्रपञ्चः असन् इति न वक्तव्यम् इति। असत्त्वे हि कथं सद्विज्ञानेन विज्ञातः स्यात् शशविषाणवत्। सद्विज्ञानेन असत्पदार्थः कथं विज्ञातः भवति। सद्विज्ञानेन तद्विलक्षणः असत्पदार्थः कथं विज्ञातः भवति। नहि मृत्पिण्डे विज्ञाते सति शशविषाणं विज्ञातं भवति। तथा प्रपञ्चोऽपि स्यात् ततस्तु प्रस्तुतहानिरेव स्यात् इति। एकोऽपि आत्मा अंतःकरण उपाधि भेदात् भिन्नः जीव इत्युच्यते। जीवभेदाच्च बंध मुक्ति व्यवस्थापि उपपन्ना इति। तदिदम् अयुक्तं। तत्र मया मध्ये अन्यथा उक्तमस्ति, इदं सर्वं तु खण्ड्यते। इदं सर्वं तु खण्ड्यते नाम इदानीं कः पक्षः प्रचलति इति चेत् उपादान उपादेय भावः ब्रह्मणः उपादानत्वं जगतः उपादेयत्वम् इति पक्षः प्रचलति। जगतः सत्यत्वं एते वदन्ति। जगतः सत्यत्वं वदन्ति परिणामवादिनां पक्षः इदानीं प्रचलति। अतः परिणामवादानुसारेण कारणविज्ञानेन कार्यविज्ञानम् उक्तमस्ति। तत्र ब्रह्म कारणम् उपादानकारणं प्रपञ्चः उपादेयः कारणविज्ञानात् कार्यं विज्ञातं भवति इति एतैः उक्तमस्ति। तत्र कश्चित् प्रश्नः भवति, तन्मते एव कश्चित् प्रश्नः भवति, तत्र बन्ध मोक्ष व्यवस्था कथं भवति। कश्चित् बद्धः कश्चित् मुक्तः इति व्यवस्था लोके वर्तते। कश्चित् बद्धः कश्चित् मुक्तः इति व्यवस्था लोके वर्तते। इयं व्यवस्था कथं संगच्छति। कुतः भवतां मते ब्रह्म एकमेव स्वीकृतं, सर्वोऽपि प्रपञ्चः ब्रह्म परिणामः इत्युच्यते। यदि ब्रह्मैव जीवः ब्रह्मैव इति यदि उच्यते तर्हि जीवभेदाभावात् कश्चन बद्धः कश्चन मुक्तः इति व्यवस्था कथम् इति चेत् अंतःकरणरूपः यः उपाधि तद्भेदात् ब्रह्म भिन्नं भवति। पश्यतु, यथा एकः आकाशः घट मठादिभेदेन घटाकाशः मठाकाशः इति व्यपदिश्यते।
एकः आकाशः घटमठादिभेदेन घटाकाशः मठाकाशः इति व्यपदिश्यते। अंतःकरण उपाधिभेदात् भिन्नः सः जीवः इत्युच्यते। जीवभेदाच्च बद्ध बंध मुक्ति व्यवस्था इत्युक्तम्। तदिदम् अयुक्तम्, तदिदम् अयुक्तम्। तदिदं नाम अयं परिणामवादः अयुक्तः। परिणामवादेन जगतः सत्यत्व उपादानम् अयुक्तम्। चिद्रूपस्य आत्मनः जडरूप परिणाम असंभवः। आत्मा तु चिद्रूपः। अयं चिद्रूपः आत्मा जड़ रूपतया कथं परिणमति? चिद्रूपः आत्मा जड़ रूपतया कथं परिणामं प्राप्नोति इति अत्र प्रश्नः क्रियते। एकत्वे च आत्मनः सर्वशरीरेषु प्रतिसंधानं स्यात्। आत्मा यदि एकः तदा सर्वशरीरेषु आत्मनः प्रतिसंधानं स्यात्। प्रतिसंधानं स्यात् कथम्? अहं देवदत्तः, अहं यज्ञदत्तः, अहं श्रीरामः, अहं मुकुन्दः इति ममैव प्रतिसंधानं स्यात्। एकस्य पुरुषस्य सर्वशरीरेषु प्रतिसंधानं नास्ति। अनन्तरं मम देवदत्तशरीरे सुखं, यज्ञदत्तशरीरे दुःखं वर्तते। यदि आत्मा एकः, लोके उच्यते किल, मम गृहद्वयम् अस्ति, तस्मिन् गृहे वातः सम्यक् नास्ति, तस्मिन् गृहे दुःखम् अस्ति, अन्यस्मिन् गृहे मम सुखम् अस्ति इति कश्चन वदति। तद्वत् आत्मा यदि एकः तदा सर्वशरीरेषु अहम् इति प्रतिसंधानं स्यात्। यथा पादे मे सुखं शिरसि मे वेदना इति उच्यते, तद्वत् सर्वपुरुषाणां लोके सर्वशरीरे यानि सुखानि दुःखानि जायन्ते तेषां सर्वेषामपि उपलब्धिः स्यात्। अन्तःकरणभेदात् व्यवस्था इति चेत् तत्र उच्यते अन्तःकरणभेदात् व्यवस्था भवति। अन्तःकरणभेदात् व्यवस्था भवति इति यदि उच्यते न अचेतनत्वात्, अचेतनत्वात् न हि अन्तःकरणं सुखदुःखे अनुभवति अचेतनत्वात्। अन्तःकरणं सुखदुःखयोः अनुभवं न करोति। अतः अन्तःकरणभेदात् व्यवस्था इति वक्तुं न शक्यते। न कोऽर्थः? अन्तःकरणमेव जीवः इति यदि उच्यते, अन्तःकरणस्य अचेतनत्वात् सुखदुःख अनुभवः उपपादयितुं न शक्यः। आत्मा तु अनुभविता, स च सर्वत्र एक इति। कः प्रतिसंधानं वारयेत्? आत्मा अनुभविता, सः एक एव। अतः प्रतिसंधानं कः वारयेत्? तस्मात् इदमपि नातीव सुन्दरम्, इदमपि परिणाम उपपादनमपि न अतीव सुन्दरम् इति। अयं परिणामवादः विशिष्टाद्वैत सिद्धान्ते स्वीक्रियते, परन्तु एवं स्वरूप परिणामः तैः नोच्यते। परिणामात् इति सूत्रमस्ति। परिणामात् नाम परिणाम विशेषादित्यर्थः। यथा वा ब्रह्मसूत्रेषु शब्दादेव प्रमितः इत्युक्तौ शब्दशब्दः शब्दविशेषपरः। यथा च अदृश्यत्वादिगुणकः धर्मोक्तेः इत्यत्र धर्मशब्दः धर्मविशेषपरः। तद्वत् परिणामात् इति सूत्रे परिणामशब्दः परिणामविशेषपरः। अयं कश्चन परिणामविशेषः यः परिणामः ब्रह्मणि स्वरूपविकारं तत्प्रयुक्तदोषाश्च नापादयति इति ते वदन्ति। परन्तु स्वरूपपरिणामपक्षः प्राचीनानां वर्तते, तं परिणामपक्षम् अयं खण्डयति। इतः परं सांख्याः निरूप्यन्ते। ते वदन्ति जगत् प्रकृतिपरिणामं, प्रकृतेः परिणामः जगत् इति ते वदन्ति। ते हि आत्मभेदं स्वीकुर्वन्ति। तेषां मते बहवः आत्मानः स्वीकृताः, बहवः आत्मानः तेषां पक्षे स्वीकृताः। तथैव जगत् इदं प्रकृति परिणाम रूपम् इत्यपि स्वीकृतं। सांख्यं द्विविधं वर्तते, निरीश्वरं सेश्वरञ्च। निरीश्वरवादिनः प्राधान्येन
उच्यन्ते सांख्यसिद्धान्ते, यतः तेषां पक्षे एव ग्रन्थाः बहवः सन्ति। तेषां यत् उपपादनम् अस्ति तद् उपपादनं तेश्वर सांख्यपक्षेपि स्वीक्रियते, परन्तु ईश्वरः अधिकतया निमित्तकारणतया स्वीक्रियते इति विशेषः। प्रकृतिः अचेतना त्रिगुणात्मिका प्रधान शब्दाभिधेय महदादि विशेष पर्यन्तेन प्रपंच रूपेण चेतनानाम् उपभोगाय परिणमति इति। तत्र स्पष्टमिदं सर्वेपि जानन्ति। प्रकृतिः अचेतन पदार्थः, सत्त्वरजस्तमोमयी, सत्त्वं रजः तमः इति त्रयः गुणाः, तेषां गुणशब्देन व्यवहारः, परन्तु सत्वं रजः तमः इति त्रयाणां गुणानां समूहः प्रकृतिः। प्रकृतौ एते गुणाः न सन्ति। सत्वं रजः तमः इति गुणत्रयमयी प्रकृतिः इति सांख्यमतं। प्रकृतेः प्रधानम् इति नाम महदादि विशेषपर्यन्तेन महत् अहङ्कारः इति क्रमेण विशेषाः महदाद्या विशेषान्ता ह्यण्डमुत्पादयन्ति इति स्मृतिवाक्यं वर्तते। एवं प्रपञ्चरूपेण चेतनानाम् उपभोगाय परिणमति। पुरुषोऽस्ति भोक्तृभावः, चेतनानाम् उपभोगाय अयं परिणामः भवति इति। सेश्वरवादिनोऽपि एवमाहुः। इदं तु सेश्वरवादिनाम् इष्टमेव, परन्तु विशेषः पुरुषशब्दाभिधेयम् ईश्वरं ते स्वीकुर्वन्ति। क्लेश कर्म विपाकाशैः अपरामृष्टः इति ते वदन्ति। क्लेश कर्म विपाक आशयैः अपरामृष्टः इति इदं सूत्रं तत्र वर्तते। एतादृशं सूत्रं तत्र वर्तते। उदयनाचार्यैः क्लेश कर्म विपाकाशैः अपरामृष्टः निर्माणकायम् अधिष्ठाय संप्रदाय प्रद्योतकः अनुग्राहकश्चेति पातञ्जलाः इति लिखितमस्ति। तादृशपुरुषः तैः स्वीक्रियते। सुलभतया ज्ञातव्यं चेत् निमित्तकारणम् ईश्वरः तैः स्वीकृतः वर्तते। प्रकृतिः जगत् सृजति, अधिष्ठाता भवति ईश्वरः। यथा हि संस्कृतं क्षेत्रम् अधिष्ठाय तत्संपर्कवशात् बीजम् अंकुरादिक्रमेण महान्तं वृक्षमारभत। संस्कृतं क्षेत्रम् अधिष्ठाय तत्संपर्कवशात् बीजम् अंकुरादिक्रमेण महान्तं वृक्षमारभत। तथा क्षेत्रस्थाने ईश्वरः वर्तते। अतएव श्रुतिः वदति ब्रह्मवनं ब्रह्म स वृक्षासीत् इति। तत्र क्षेत्रम् इति दृष्टान्तः। यथा क्षेत्रस्य उपादानत्वं नास्ति, अधिष्ठानत्वम् अस्ति, तथा ब्रह्मणोऽपि अधिष्ठानत्वम् अस्ति इति प्रतिपादनार्थम्। तथा सर्वव्यापिनम् ईश्वरम् अधिष्ठाय सर्वव्यापिनी प्रकृतिः तत्संसर्गवशात् महदहंकार तन्मात्रादिक्रमेण परिणमन्ती विशेषान्तं प्रपञ्चम् आरभते। पश्यन्तु, परिणमन्ती प्रकृतिः, अहंकार तन्मात्रादिक्रमेण परिणमन्ती प्रकृतिः, विशेषान्तं नाम घटपटादिः विशेषः, तावत्पर्यन्तं प्रपञ्चम् आरभते इति। इतिहासपुराणेष्वपि प्रायेण एतदेव मतं। तदेव मया उक्तं किल, महदाद्या विशेषान्ता हि अण्डम् उत्पादयन्ति ते। तत्र पौराणिकानाम् इदमेव मतं वर्तते, ऐतिहासिकानाम् इदमेव मतं वर्तते। सेयं प्रकृत्युपादाना सृष्टिः, ईश्वरः निमित्तमात्रं, क्षेत्रज्ञास्तु भोक्तारः, प्रकृतिरेव तु सर्वकार्याणां कर्त्री इति भोग्य। कर्त्री नाम प्रकृत्या एव सर्वाणि कार्याणि भवन्ति इति कृत्वा प्रकृतेः भोग्यत्वं भवति। सा च प्रकृतिः सर्वत्र एका, भोक्तॄणां भेदात् बद्धमुक्तव्यवस्थोपत्तिः। प्रकृतिः सर्वेषां समाना, इमां प्रकृतिं सर्वेपि भुञ्जते। आत्मस्वरूपभेदात् बद्धमुक्तव्यवस्था भवति। पश्यतु, ग्रामे एकं क्षेत्रं वर्तते। तस्मिन् क्षेत्रे क्षेत्रस्वामी बीजादि प्ररोहं साधयति। तत्र बहवः
उपयोगं कुर्वन्ति। क्षेत्रस्वामी तावत् सस्य वृद्धौ सत्यां बीजानि तत्र तण्डुलादिमयानि यदा भवन्ति तथा अनुभवति तावदेव तस्य कार्यं। तत्र बहवः कृषकाः कार्यं कुर्वन्ति। अजाः गावः तदा तदा चरन्ति, मूषकाः चरन्ति, सर्पाः प्रसर्पन्ति। भिन्न भिन्न जनाः भिन्न भिन्न कार्यार्थं क्षेत्रं प्रति गच्छन्ति। तर्हि इदम् एकं क्षेत्रं बहूनां भोगाय कल्पते वा न वा? भोगाय कल्पते एकमेव क्षेत्रं, भिन्न भिन्नः भवति। सः भोगः भिन्न भिन्नः भवति, एकरूपः न भवति। तदेव वदति तथा च अजामेकां लोहितशुक्लकृष्णां बह्वीः प्रजाः जनयन्तीं स्वरूपाः अजो ह्येकः जुषमाणः अनुशयते जहातेन भुक्तभोगा अजः अन्यः किं भवति? लोहितशुक्लकृष्णां सत्वरजस्तमोमयीं एकाम् अजां प्रकृतिं बह्वीः प्रजाः जनयन्तीं। सा कीदृशी प्रकृतिः? बह्वीः प्रजाः जनयन्ति स्वरूपाः। सारूप्यमपि अपेक्षितं। तत्र सुखदुःखमोहात्मकम् इदं जगत्। सुखदुःखमोहात्मकस्य जगतः तत्स्वरूपैव प्रकृतिः निदानं कारणं भवितुमर्हति। अजो ह्येकः जुषमाणः अनुशेते। जीवः जुषमाणः अनुशेते, अन्यः भुक्तभोगां जहाति। बद्धः जुषमाणः अनुशेते, येनां प्रकृतिं मुक्तः त्यजति। जहात्येनां भुक्तभोगाम् अन्यः जहाति इति व्यक्तमेव भोग्याया प्रकृतेः रजसत्त्वतमोरूपायाः एकत्वं भोक्तॄणां भेदात् बद्धमुक्तव्यवस्थानं च दर्शितम्। इदं व्यक्तमेव प्रतिपादयति वेदवाक्यं। सत्त्वरजस्तमोमयी प्रकृतिः एका, भोक्तारः भिन्नाः, अजो ह्येकः जुषमाणः अनुशेते इत्यत्र एकः शब्दः वर्तते। जहाति येनां भुक्तभोगाम् अजः अन्यः इति तदपेक्षया अन्यः उक्तः। एवञ्च बद्धमुक्तव्यवस्था शास्त्रेणैव प्रतिपादिता इति। ऐकात्म्यवादास्तर्हि औपनिषदः कथम् अवैलक्षण्येनेति ब्रूमः। तर्हि वेदे ऐकात्यवादाः सन्ति। ऐतदात्म्यमिदं सर्वं यत्र त्वस्य सर्वम् आत्मैव अभूत् तत्केन कं पश्येत् आत्मैवेदं सर्वं। एतादृशवाक्यानि बहूनि सन्ति। तत्र का गतिः इति चेत् सर्वेषाम् आत्मनाम् अवैलक्षण्यं वर्तते। सर्वेपि आत्मानः चित्स्वरूपाः, परस्परम् अविलक्षणाः। तादृश अवैलक्षण्यम् आश्रित्य सेयं गुर्जरीतिवत् प्रयोगः भवति। तदेव वदति भेदशब्दो हि वैलक्षण्यवचनः लोके प्रसिद्धः, तथा हि सुसदृशेषु वक्तारो भवन्ति। नास्य अस्य च कश्चित् भेदोऽस्ति, अस्य च कश्चन भेदः नास्ति इति लोके वक्तारः भवन्ति किल। तथा आत्मनामपि नर पशु तिर्यक् भेद भिन्न शरीरवर्तिनां शरीर संबंधम् अपोह्य केवलं नैजरूपेण निरूप्यमाणानां पद्मरजः परमाणुद्वयवत् किञ्चिदपि वैलक्षण्यम् अस्ति इति अनेन अभिप्रायेण एकत्ववादाः नानात्वनिषेधवादाश्च। तत्र निर्दोषं हि समं ब्रह्म इति भगवतः वचनं। समं नाम एकम् इत्यर्थः। ब्रह्म इति शब्दस्य शुद्ध जीवस्वरूपम् इत्यर्थः। यद्यपि जीवाः बहवः, तर्हि समम् इति कथम् उक्तम् इति चेत् तत्रापि स्वरूपतः एकत्वं नास्ति। अदे वदति लोके सौसादृश्यम् आश्रित्य अभेदव्यवहारः वर्तते। तस्य अस्य च को भेदो नास्ति। नरः पशुः तिर्यक् इत्यादि रूपेण शरीराणि भिन्नानि,
तत्र तत्र वर्तमानाः आत्मानः न भिन्नाः आत्मानः भिन्नरूपाः न भवन्ति शरीरे वैलक्षण्यम् अस्ति चेदपि आत्मनि वैलक्षण्यं नास्ति यथा पद्मरजः परमाणुद्वयवत् पद्मस्य परागः वर्तते परागो नाम रजः तद्वयं रजः परमाणुद्वयं भिन्नमिति कथं वक्तुं शक्यते अस्माभिः एकरूपमेव भवति तद्वत् वैलक्षण्यं किमपि नास्ति इत्यभिप्रायेण उक्तं स्वरूपभेदस्तु अस्त्येव एकत्ववादाः एतदभिप्रायका एव नानात्वनिषेधवादाश्च एतदभिप्रायमेव च एतदपि भगवद्वासुदेव वचनं विद्या विनय संपन्ने ब्राह्मणे गविहस्तिनि शुनिचैव स्वपाके च पंडिताः समदर्शिनः इति इंद्रो अस्य गीतावाक्यस्य अर्थस्तु ज्ञायते विद्या विनय संपन्नः ब्राह्मणः गवी हस्तिनि शुनि चैव स्वपाके च पंडिताः समदर्शिनः नाम सर्वत्र वर्तमानः आत्मा एकरूपः एव इत्यर्थः तत्र शरीरे यद्यपि वैलक्षण्यम् अस्ति शरीराणि तानि सर्वथा भिन्नानि गजम् आनय इत्युक्तौ तत्र गौः आनीयते चेत् कोपः एव भवति उभयत्रापि आत्मा अस्ति इति वक्तुं न शक्यते आत्मा तु सर्वत्र अविलक्षणः शरीरं तु विलक्षणम् इति तात्पर्यम् इदं भगवतः वासुदेवस्य इष्टं तथैव इन्द्रो मायाभिः पुरुरूपयीयते इन्द्रः मायाभिः बहुरूपः भवति स्वयं अविलक्षणोऽपि आत्मा नर पश्वादि विचित्र शरीर संपर्कवशात् भ्रान्त्या स्वयमपि विलक्षण रूपः प्रतीयते इति सः वदति इति सः वेदः वदति पुरुरूपः इत्यस्य विलक्षण रूपः इति व्याख्यानं कृतम् एतैः ये च मुक्तानां क्षेत्रज्ञानां ईश्वरेण सह एकत्ववादाः तेपि अत्यन्त साम्याद् वैलक्षण्याभावाच्च तत्र मुक्तानां क्षेत्रज्ञानां ईश्वरेण सह एकत्ववादाः सन्ति नेहना नास्ति किञ्चन ऐतदात्म्यमिदं सर्वं तत्त्वमसि श्वेतकेतो बहूनि वाक्यानि सन्ति तेषां वाक्यानां का गतिः इति चेत् अत्यन्त साम्यम् अस्ति अत्यंत साम्य प्रतिपादकानि इमानि वाक्यानि वैलक्षण्यं नास्ति तथा च श्रुत्यन्तरम् अत्यंत साम्यम् ईश्वरेण इदं निरूपणं सेश्वर सांख्यमते निरीश्वर सांख्यास्तु अस्य वाक्यस्य अर्थवर्णने अन्यां रीतिम् आश्रयेयुः ईश्वरेण सह एकत्ववादाः वैलक्षण्य अभावात् उपपाद्यन्ते वैलक्षण्य अभावादेव एकत्वम् उपपादनीयम् इत्यत्र नियामकं किं यदा पश्यते रुक्मवर्णं कर्तारमीशं पुरुषं ब्रह्म योनिं तदा विद्वान् पुण्यपापे विधूय निरञ्जनः परमं साम्योपैति ईश्वर सादृश्यापत्तिरेव मोक्षः इति स्पष्टमत्र उच्यते यदा पश्यः इति द्रष्टा इत्यर्थे द्रष्टा इत्यर्थे तत्र अस्माभिः दर्शन समानाकार ज्ञानं यस्य जातं सः पश्यः इति उच्यते अत्र पश्यः इति तु द्रष्टा इत्यर्थः स्वीकर्तव्यः सांख्यमते पश्यते रुक्मवर्णं कर्तारम् ईशं पुरुषं ब्रह्म योनिं तदा विद्वान् पुण्यपापे विधूय निरञ्जन परमं साम्योपैति अत्र सेश्वर सांख्यमते उपपादनार्थं तत्र महान् क्लेशः नास्ति कथञ्चित् ईश्वरे एते शब्दाः योजयितव्याः तथा च भगवता वासुदेवेनाप्युक्तम् इदं ज्ञानम् उपाश्रित्य मम तत्त्वज्ञानम् उपाश्रित्य मम साधर्म्यम् आश्रिताः सर्गेऽपि नोपजायन्ते प्रलये न व्यथन्ति च इति मम साधर्म्यम् आगताः इत्युक्तवान् ईश्वरेण सह एकत्वम् आगताः इति नोक्तवान् साधर्म्यम् आगतवान् सादृश्यम् आगतवान् जीवः इत्येव तत्र उच्यते अतः तत्र
ಸೇಶ್ವರ ಸಾಂಖ್ಯಮತೆ ಅನುಪಪತ್ತಿः नास्ति। इतः श्वः वदामि।